श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकम्। श्री सुदर्शनाष्टके षष्ठः श्लोकः। अस्मिन् श्लोके गदायुधस्य प्रस्तावः दृश्यते। श्री सुदर्शनस्य निरतिशयकरुणाविशेषः अत्र प्रतिपाद्यते। प्रतिमुखालीढबन्धुरा पृथुमहाहेतिदन्तुरा विकटमाया बहिष्कृत विविधमाला परिष्कृत स्थिरमहायन्त्रतन्त्रित दृढदया तन्त्रयन्त्रित जय जय श्री सुदर्शना जय जय श्री सुदर्शना। आदौ पदशः अर्थः कः इति ज्ञास्यामः वयम्। प्रतिमुखालीढबन्धुर, प्रतिमुखालीढ इति प्रहरणावसरे वीरस्य कस्यचन भङ्गिमाविशेषः। दक्षिणपादम् अग्रे कृत्वा वामपादं पृष्ठतः किञ्चिदाकुञ्च्य तिष्ठति यदा सा अवस्था अथवा अवस्थाविशेषः सः प्रत्यालीढशब्देन उच्यते। श्रीगोपालविंशति इति वेदान्तदेशिकविरचितस्तुतौ तत्रापि प्रत्यालीढस्थितिमधिगतां प्राप्तगाढाङ्गपाळिम् इति तत्रापि आलीढशब्दस्य उल्लेखः दृश्यते। बन्धुर इत्युक्ते ईषत् निम्न अस्य रम्यः सुन्दरः इत्यपि अर्थः वर्तते। प्रतिमुखालीढ इत्यनेन आश्रितसंरक्षणे सर्वदा संसिद्धः वीरः वीरवत् तिष्ठति इति अर्थः गम्यते। पृथुमहाहेतिदन्तुर, हेतिशब्दस्य आयुधम् इत्यर्थः। ऋतुभिः महद्भिः हेतिभिः अर्थात् आयुधैः दन्तुर इत्युक्ते व्याप्त, आयुधैः अलङ्कृतः इत्यर्थो भवति। नानाविधैः आयुधैः अलङ्कृतः। विकटमाला परिष्कृत, विकटशब्दस्य विशालः बृहत् इत्यर्थः। मालाभिः स्रग्भिः परिष्कृत अलङ्कृत विविधमाला विशेषैः विशालैः मालाविशेषैः समन्वितः इत्यर्थो भवति। विविधमाया बहिष्कृत, विविधाः अनेकाः, मायाभिः अर्थात् अज्ञान अन्यथाज्ञानादि मायाभिः बहिष्कृत तच्छून्य इति भावः। परिष्कृत इत्यस्य बहिष्कृत इति पूर्व पदे यदुक्तं विकटमाला परिष्कृत इति, एवञ्च अत्र विविधमाला बहिष्कृत इति अत्र शब्दालङ्कारः स्वरसः। स्थिरमहायन्त्रतन्त्रित, स्थिरः अचलः, महायन्त्रे षट्कोणमिति यन्त्रविशेषे यन्त्रित प्रतिष्ठित, दृढदयातन्त्रयन्त्रित अथवा दृढदयायन्त्रतन्त्रित। दृढः अत्रापि स्थिरः चञ्चलः इति भावः। दयायन्त्रे, दया इति कृपा इति यन्त्रे, तन्त्रित वशीकृत इत्यर्थः। अत्र दया इति कल्याणगुणेन अर्थात् गुणविशेषस्य तन्तुः रज्जुः इत्यपि अर्थो वर्ण्यते। अतः कृपा अथवा करुणा इति रज्जुना स्थिरं बद्धः इत्यपि अर्थः सङ्गच्छते। अत्र एवमाहत्य तात्पर्यं सर्वदा भक्तजनसंरक्षणार्थं संसिद्धः सन् आलीढस्थितौ वर्तमानः हे सुदर्शन, ऋतुभिः विशालैः महद्भिः आयुधैः शोभमान, विविधमालाभिः विशेषतया अलङ्कृत, अज्ञान अन्यथाज्ञानादि मायासु बहिष्कृतः हे सुदर्शन,
स्थिरतया महायन्त्रे बद्ध कृपाकरुणेति गुणेन वशीकृत हे सुदर्शन जयोऽस्तु ते इति अस्य श्लोकस्य तात्पर्यम्। निगमान्तमहादेशिकाय नमः। प्रतिमुखालीढबन्धुरा पृथुमहाहेति दन्तुरा विकटमाया बहिष्कृत विविधमाला परिष्कृत स्थिरमहायन्त्रतन्त्रित दृढदया तन्त्रयन्त्रित जय जय श्री सुदर्शना जय जय श्री सुदर्शना। प्रतिमुखालीढबन्धुरा पृथुमहाहेति दन्तुरा विकटमाया बहिष्कृत विविधमाला परिष्कृत स्थिरमहायन्त्रतन्त्रित दृढदया तन्त्रयन्त्रित जय जय श्री सुदर्शना जय जय श्री सुदर्शना।